हरि ओम नमो नमः सुप्रभातम गौतम सर्वेषां स्वागतम मंगलश्लोकेन आरम्भः। ओम ब्रह्मा रुद्रकुमारः हरिवरुणयमाः वन्यदिन्द्रकुबेरः चन्द्रादित्यो सरस्वती उदधियुगणगाः वायुर्विभुजङ्गाः सिद्धानद्योऽश्विनौ श्रीः दितिरदितिसुताः मातरश्चण्डिकाद्याः वेदास्तीर्थानि यज्ञाः गणवसुमुनयः पान्तु नित्यं ग्रहाश्च मनवे वाचस्पते शुक्राय पराशराय ससुताय चाणक्याय च विदुषे नमोस्तु नवशास्त्रकर्तृभ्यः सकलार्थशास्त्रसारं जगति समालोक्य विष्णुशर्म इदं तन्त्रैः पञ्चभिः एतत् चकार सुमनोहरं शास्त्रम्। तर्हि अनुवर्तयामः। दृश्यते वा? पाठः अत्र दृश्यते वा? आं महोदय। अस्तु, धन्यवादः। इदानीम् अनुवर्तयामः। दुर्गं प्रशंसन्ति इति वयं दृष्टवन्तः गतवर्गे। नाम तस्मात् दुर्गं प्रशंसन्ति नीतिशास्त्रविदः जनाः इति उक्तम्। इदानीं चित्रग्रीवः अपि सुरक्षितं दुर्गं तिष्ठति। चित्रग्रीवः, क्षम्यतां, हिरण्यकः, मूषकः चित्रग्रीवस्य मित्रं हिरण्यकः इति नाम अस्ति। अथ चित्रग्रीवः बिलं प्राप्य, बिलम् आसाद्य नाम बिलं प्राप्य उच्चस्वरेण तारस्वरेण, एवं संस्कृतभाषायाः अभ्यासः अत्र अतीव वर्तते। अत्र लघु लघु वाक्यानि, लघु लघु पदानि अस्माकं सर्वेषामपि लाभाय श्रुत्वा एतत् प्रोवाच, तारस्वरेण प्रोवाच। कः उवाच? चित्रग्रीवः। भो भो मित्र हिरण्यक, भो भो मित्र हिरण्यक, सत्वरम् आगच्छ, शीघ्रम् आगच्छ। किमर्थं शीघ्रम् आगच्छ? महती मे व्यसन अवस्था वर्तते, महती मम अवस्था वर्तते। कीदृश अवस्था वर्तते? सुख अवस्था वर्तते वा? व्यसन अवस्था वर्तते वा? जालपञ्जरे बद्धाः वयं सर्वे, जालपञ्जरे वयं बद्धाः। तत्र सुखं नास्ति, इदानीं व्यसनावस्था एव अस्ति। तत् श्रुत्वा हिरण्यकः अपि बिलदुर्ग अन्तर्गतः एव, नाम बहिर्न आगच्छति। एतावत् पर्यन्तम् अन्तर्गतः एव स्थित्वा, अन्तर्भूत्वा हिरण्यकः अपि अन्तर्गतः सन् प्रोवाच। इदानीं पूर्वं कः प्रोवाच? पूर्वं चित्रग्रीवः प्रोवाच। अधुना कः प्रोवाच? हिरण्यकः प्रोवाच। कुतः प्रोवाच? बिलदुर्ग अन्तर्गतः एव प्रोवाच किल? स्पष्टमेतावत् खलु। किमर्थं बिलदुर्ग अन्तर्गतः? तत्र सेफ्टी भवति किल। दुर्गं प्रशंसन्ति नाम दुर्गे स्थित्वा शत्रून् विशिष्य मूषिकस्य प्राणहानिः सर्वदा भवति। सर्पाः भवन्ति, अनेके जन्तवः भवन्ति, मार्जाराः भवन्ति, इत्यादि जन्तवः भवन्ति वने। तत्र बिलं स्थापयित्वा मूषकः सुखं जीवति तत्र। इत्युक्ते सेफ्टी, तत्र रक्षणं, सुरक्षणं कथम्। Even positioning ourselves in all times in safe places is smart thing to do. So अतः अत्र हिरण्यकः स्मार्ट, वेरी स्मार्ट इति अर्थः अस्ति अत्र। बिलदुर्ग अन्तर्गतः प्रोवाच। भो भो, भोः को भवान्? This is also simple and very nice sentence. भोः का भवति? Same thing. भोः को भवान्? किमर्थम् आयातः? किं कारणम्? Every little sentence here is very useful for us. Like लघु लघु वाक्यमपि अस्माकम् उपयोगः वर्तते।
उपयोगकरं वर्तते। कीदृक् ते व्यसन अवस्थानं कीदृक् तत् कथ्यताम् इति हिरण्यकः प्रोवाच। तत् श्रुत्वा तत् प्लस श्रुत्वा तत् श्रुत्वा चित्रग्रीवः किम् आह भोः चित्रग्रीवो नाम कपोतराजः अहम्। स्वपरिचयं ते सुहृत्, आई एम योर फ्रेंड। ते सुहृत्, तव सुहृत्, तव सुहृत्, तव मित्रं। तत् तत् इत्युक्ते तस्मात् कारणात्, तत् इत्युक्ते तस्मात् कारणात् सत्वरम् आगच्छ, तत् सत्वरम् आगच्छ इति। गुरुतरं प्रयोजनम् अस्ति, सामान्य प्रयोजनम् अस्ति वा इत्युक्ते अधिकम् अधिकं गुरुतरम्। अत्र गुरुतरमपि एकं मुख्यं पदमस्ति अस्माकम्, इत्युक्ते मुख्यं प्रयोजनम् एकम् अस्ति इति। तदपि अस्माकम् अत्र अत्र पश्यामः, भाष्यमध्ये पश्यामः। भाष्यम् एकवारं पश्यन्तु, भवन्तः अपि जानन्ति। तारस्वरेण दीर्घस्वरेण सत्वरं शीघ्रं महती इत्युक्ते विपुला व्यसनावस्था आपत्तिकालिकी दशा। व्यसनावस्था इत्युक्ते आपत्तिकालिकी दशा, व्यसन अवस्थानं विपत् कालस्थितिः सुहृत् मित्रं गुरुतरम् इत्युक्ते महत्वपूर्णम् इति अस्ति। प्रयोजनम् इत्युक्ते कार्यम्। एवं भाष्यमध्ये अपि एकवारं पश्यामश्चेत् भवतां स्पष्टं भवति। गुरुतरं प्रयोजनम् अस्ति, गुरुतरं प्रयोजनम् अस्ति इत्युक्ते महत्वपूर्णं कार्यमेतत् वर्तते, अतः शीघ्रम् आगच्छतु इति। तदाकर्ण्य पुलकिततनुः, पुलकिततनुः अपि सम्यक् पदमस्ति। पुलकिततनुः इत्युक्ते किं? सन्तोषं जनयति श्रुत्वा। पुलकिततनुः इत्युक्ते रोमाञ्चितदेहः, तनुः इत्युक्ते देहः, पुलकित इत्युक्ते रोमाञ्चितदेहः। किमर्थं चेत् केचन भवन्ति तथा, श्रवणेन एव केचन मित्राणि, कानिचन मित्राणि अस्माकमपि भवन्ति, श्रवणेन एव आनन्दम् आगच्छति, सन्ति किल, केचन भवन्ति तथा। तदर्थं पुलकिततनुः भवति, रोमाञ्चितदेहः। तदाकर्ण्य पुलकिततनुः प्रहृष्टात्मा, प्रहृष्टात्मा इत्यपि उत्तमं पदमस्ति। तत् प्रहृष्टात्मा इत्युक्ते प्रसन्नहृदयः। स्थिरमनाः इत्युक्ते स्वस्थमनाः, इत्युक्ते didn't lose the stability, still stable. That's important, no? Stiramanaha tvaramanaha nishkrantah. So when you are getting out in excitement, you cannot trip, you know. You have to be, that is the greatness of great people. स्थिरमनाः ते भवन्ति, त्वरमाणः तु निष्क्रान्तः, बहिरागच्छन्ति। अथवा साधु इदम् उच्यते। साधु इदम् उच्यते इत्युक्ते किम् उच्यते? साधु, साधु इत्युक्ते सूक्ति सुभाषितं भवति तत्र। सुहृदः स्नेहसम्पन्नाः लोचनानन्ददायिनः। सुहृदः स्नेहसम्पन्नाः ये भवन्ति, ये लोचन इत्युक्ते नेत्र, नेत्राणाम् आनन्दं ये कारयन्ति, ते आनन्ददायिनः, आनन्दं ददाति ये सुहृदः, ये जनाः, ये मित्राणि। स्नेहसम्पन्नाः, स्नेहयुक्ताः भवन्ति ते किल, तेव आनन्दं जनयन्ति किल, नेत्रे अपि। अत्र नेत्र उत्फुल्लं भवति, नेत्रमपि। गृहे गृहवतां नित्यं नागच्छन्ति महात्मनां। महात्मनां गृहे इत्युक्ते गृहवतां, महात्मनां गृहं भवति किल, नित्यं
एतादृशजनाः नित्यम् आगच्छन्ति वा नित्यं न आगच्छन्ति वा इति प्रश्नः। अतीव सन्तोषजनकं कारयन्ति ये मित्राणि भवन्ति ते सर्वदा आगच्छन्ति वा? कदाचित् एव आगच्छन्ति किल, कदाचित् एव आगच्छन्ति। ओन्ली पार्टी टाइम्स और फेस्टिवल टाइम्स लाइक दैट और ओकेजन्स यत्र यत्र भवन्ति कार्यक्रमाः भवन्ति तदा एव आगच्छन्ति। एवं साधुजनाः अपि सर्वदा न आगच्छन्ति गृहेषु इति अर्थः। मित्राणि अपि तथा न आगच्छन्ति, इत्युक्ते बहु विरलाः ते आगच्छन्ति इति अर्थः। सुहृदः सेह सम्पन्नाः लोचनानन्ददायिनः गृहे गृहवतां नित्यं नागच्छन्ति महात्मनाम्। अतः इदानीं मुख्यमस्ति यत् समयः इदानीं भवति तत्सर्वं लोचनानन्ददायिनः इत्युक्ते नयनानन्दकारकाः। पृष्टमस्ति नयनानन्दकारकाः ते सुहृदः इत्युक्ते मित्राणि। एवम् अत्र भाष्यमपि अत्र वर्तते। अग्रे आदित्यस्य उदयं तात ताम्बूलं भारती कथा इष्टा भार्या सुमित्रं च अपूर्वाणि दिने दिने। इत्युक्ते किम् इति अत्र पश्यन्तु। आदित्यस्य उदयः इत्युक्ते किं? सूर्योदयः। ताम्बूलम् इत्युक्ते तत् यत् रुचिकरं भवति, भोजनानन्तरं यत् स्वीकुर्वन्ति ताम्बूलं रुचिकरं भवति तदपि। यदा ताम्बूलं खादामः तदा आहा इति वदामि, एकं रुचिकरम् एतत्। भारती कथा इत्युक्ते महाभारतस्य कथा अपि तथैव भवति, अतीव रुचिकरं भवति। यदि पञ्चतन्त्रं रुचिकरं भवति तर्हि महाभारतम् इतोपि रुचिकरं भवति। एवं महाभारत कथा अपि तथैव भवति। इष्टा भार्या अथवा इष्टा पत्नी किमपि, प्रिया स्त्री वा प्रिया सुमित्रमपि इत्युक्ते इष्टमित्रमपि, एतानि सर्वाणि प्रतिदिनं दिने दिने इत्युक्ते प्रतिदिनम् अपूर्वाणि भवन्ति, इत्युक्ते नवीनानि इव भवन्ति। वयं सूर्योदयं प्रतिदिनम् अस्ति इति वयं जानीमः, परन्तु यदा अहं पश्यामि सूर्योदयं दिने दिने भिन्न भिन्न वर्णयुक्तः भवति सूर्यः। प्रतिदिनं सौन्दर्यं भवति सूर्योदय समये, अस्तमय समये अपि प्रतिदिनं सूर्यस्य सौन्दर्यं भवति तत्र, एवम् आनन्ददायकं भवति। तर्हि अपूर्वाणि इत्युक्ते किं? नूतनं नूतनम् इव आनन्दं जनयन्ति एते सर्वे। स्पष्टमस्ति वा? आदित्यस्य उदयं तात ताम्बूलं भारती कथा। ताम्बूलमपि तथैव भारती कथा अपि तदर्थमेव ताम्बूलं प्रतिदिनमपि खादितुं शक्नुवन्ति। यथा काफी प्रतिदिनं खादन्ति तथैव प्रतिदिनं यत् खादन्ति तत् किमर्थं खादन्ति चेत् तत्र नवीनमिव भवति तत् सर्वम्। अतः अपूर्वाणि दिने दिने इत्युक्ते सौन्दर्यजनकम् इति अर्थः। इष्टजनकं, सौन्दर्यजनकं, आह्लादजनकं, रुचिकरम् इति। अस्तु, अग्रे गच्छामि। सुहृदः भवने यस्य समागच्छन्ति नित्यशः चित्ते च तस्य सौख्यस्य न किञ्चित् प्रतिमं सुखम्। सुहृदः इत्युक्ते मित्रस्य भवने, यस्य भवने मित्रस्य क्षम्यतां, सुहृदः अत्र बहुवचनमपि षष्ठीविभक्तिरूपं भवति। यस्य भवने मित्राणि समागच्छन्ति नित्यं, नित्यशः इत्युक्ते नित्यं, यस्य गृहे इति, भवतां गृहे अपि मित्राणि आगच्छन्ति किल, तस्य चित्ते सौख्यस्य इत्युक्ते सुखस्य अतीव सुखम् इति, न प्रतिमं सुखम् इति अत्र दत्तं। भाष्यमपि पश्यामि, दर्शयामि। प्रतिमम् इत्युक्ते सदृशम्,
तस्य सदृशं किमपि न सुखं भवति इत्युक्ते अतीव सुखं भवति इति अस्ति। तस्य प्रतिमं सुखम् अन्यसुखं न भवति वा? तादृशसुखं यत् भवति अतीव सुख सुख सुखं जनयति, सुखं कारयति मित्रं यत् मित्रस्य आगमनेन सुखं यत् भवति तस्य अपेक्षया अन्यसुखं भवति वा? न भवति इति अस्ति। अतः अत्र किमुक्तं, न किञ्चित् प्रतिमं सुखम् इत्युक्ते तस्य समानं किमपि नास्ति इत्युक्ते तदेव अतीव सुखं जनयति इति। यस्य भवने सुहृदो भवने यस्य समागच्छन्ति नित्यशः चित्ते च तस्य सौख्यस्य न किञ्चित् प्रतिमं सुखम् इत्युक्ते अतीव सुखं भवति। यदा मित्रम् आगच्छति तदा अतीव सुखं भवति इति अर्थः अस्ति। तत्र अग्रे गच्छामः। अथ सो इति भावमस्ति अत्र। अत्र अथ इति चित्रग्रीवं कपोतं सपरिवारं पाशबद्धं जले जाले बद्धं किल ते सर्वे आलोक्य सपरिवारं इति परिवारेण सह अन्यैः कपोतैः सह बद्धम् आलोक्य हिरण्यकः सविषादम् इत्युक्ते अय्ययो इति कथम् एतत् इति सविषादम् आहा भोः किम् एतत् एतत् सर्वं किं कथम् एतत् सः भोः जानन्नपि किं पृच्छसि। अत्र स्पष्टमस्ति जानाति किमर्थं पृच्छसि उक्तं च यतः एतत् सर्वं किम् इति पृच्छति। इदानीं कपोतः वदति जानन्नपि किं पृच्छसि, सम्यक् एव जानाति किल, किमर्थं पुनः पृच्छति इति वदति। उक्तं च यतः यस्माच् च येन च यदा च यथा च यच्च यावच्च यत्र च शुभाशुभम् आत्मकर्म तस्माच्च तेन च तदा च तथा च तच्च तावच्च तत्र च कृतान्तवशः नृपैति इति वदति। अत्र बहु एतत् श्लोकम् आश्चर्यकरमस्ति। एतत् श्लोकम् इदानीं शुभकर्म वा अशुभकर्म वा भवति किल, जनानां पुण्यकर्म वा भवति पापकर्म वा भवति किल, शुभं वा अशुभम् आत्मकर्म इत्युक्ते स्वस्य कर्म। यदि अहं पुण्यकर्म करोमि वा अथवा पापकर्म करोमि वा, आत्मकर्म ममैव स्वस्य कर्म आत्मकर्म, शुभ अशुभम् आत्मकर्म। यतः पुण्यकार्यं करोमि ततः मम सिद्धिः भवति, मम अपि लाभः भवति। यतः यस्मात् कारणात् अहं पापकर्म करोमि तस्मात् कारणात् मम अपि अद्य दुःखं भवति। अद्य किमर्थम् अहं सन्तोषं भवामि, कदाचित् शुभकर्म कृतवान्। इदानीम् अद्य किमर्थम् अहं इदानीं मित्रैः सह प्रातःकाले पञ्चतन्त्रं पठामि। किमर्थं पठामि इत्युक्ते पूर्वं कदाचित् पुण्यकार्यं कृतवान्, अतः भवद्भिः सह इदानीम् इत्युक्ते यतः शुभकार्यं कृतवान् पूर्वं ततः अद्य मम कृतान्तवशात् इत्युक्ते दैववशात् तदैव उपैमि नाम तदैव प्राप्नोमि इदानीम्। अतः कपोतः वदति अहं कदाचित् एतादृश पापकर्म कृतवान् स्यात् इति वदति। यतः शुभकार्यं करोमि अशुभकार्यं करोमि तस्मात् कारणात् तदैव प्राप्नोमि। किमर्थं? कृतान्तवशात्। कृतान्तवशात् इत्युक्ते ब्रह्म विधि। येन कारणेन शुभकार्यं करोमि वा अशुभकार्यं करोमि वा तेन कारणेन एव प्राप्नोमि कृतान्तवशात् इति एकम्।
यदा यस्मिन् समये अहं पुण्यकार्यं वा पापकार्यं वा करोमि तस्मिन् काले एव कृतान्तवशात् पापं वा पुण्यं वा पुनः प्राप्नोमि। इत्युक्ते कदाचित् पूर्वम् अहं प्रातःकाले मित्रैः सह किमपि पुण्यकार्यं कृतवान्, इदानीमपि प्रातःकाले मित्रैः सह पञ्चतन्त्रं पठामि तादृशं। यस्मिन् काले पुण्यकार्यं करोमि तस्मिन् काले पुनः पुण्यं प्राप्नोमि, यस्मिन् काले पापं करोमि तस्मिन् काले पापफलमपि प्राप्नोमि। यथा येन प्रकारेण शुभकार्यं वा पापकार्यं वा करोमि तेन प्रकारेणैव ब्रह्म पुनः मम कृतान्तवशात् तदैव प्रापयति ब्रह्म मम इति। तच्च यत् यत् पापकार्यं करोमि यत् पुण्यकार्यं करोमि तत्तेव पुण्यफलं वा पापफलं वा ददाति भगवान्। यावच्च इत्युक्ते यावत् परिमाणं पुण्यकार्यं करोमि पापकार्यं करोमि तावत् परिमाणमेव कृतान्तवशात् पापफलं वा पुण्यफलं वा प्राप्नोमि। यत्र यत्र पापकार्यं वा पुण्यकार्यं वा करोमि तत्र तादृशमेव पापफलं वा पुण्यफलं वा बहु सम्यक् अस्ति तत्। अतः यस्माच्च येन च यदा च यथा च यच्च यावच्च यत्र च शुभाशुभम् आत्मकर्म तस्माच्च तेन च तदा च तथा च तच्च तावच्च तत्र च कृतान्तवशादुपैति इति श्लोकः। कृपया अनुवदन्तु भवन्तः। सम्यक् अस्ति श्लोकम् एतत्, बहु गहनमपि अस्ति अर्थं। यस्माच्च येन च यदा च यथा च यच्च यस्माच्च येन च यदा च यच्च यस्माच्च येन च यदा च यथा च यच्च यस्माच्च येन च यदा च यथा च यच्च यावच्च यत्र च शुभाशुभमात्मकर्म यावच्च यत्र च शुभाशुभम् शुभाशुभमात्मकर्म यस्माच्च येन च यदा च यथा च यच्च यस्माच्च येन च तेन यदा च च तदा च यथा तथा यच्च च यावच्च यत्र च शुभाशुभम् आत्मकर्म यावच्च यच्च शुभाशुभम् आत्मकर्म आत्मकर्म तस्माच्च तेन च तदा च तथा च तच्च तस्माच्च तस्माच्च तेन च तदा च तथा च तच्च तावच्च तत्र च कृतान्तवशात् उपैति तावच्च तत्र च कृतान्तवशात्तुपेति यस्माच्च येन च यदा च यथा च यच्च यावच्च यत्र च शुभाशुभमात्मकर्म तस्माच्च तेन च तदा च तथा च तच्च तावच्च तत्र च कृतान्तवशात् उपैति। एवं Yes. प्रसिद्धम् एकं श्लोकमस्ति। तत् प्राप्तं मया एतत् बन्धनम्। इदानीं चित्रभिः भवति तस्मात् कारणात् एतत् बन्धनं प्राप्तम् इति अस्ति। इत्युक्ते तत् तथा भवति लोके इति अर्थः। अस्माकं सुखं वा दुःखं वा किमर्थं भवति चेत् इदानीम् अत्र उत्तरमस्ति। किमर्थमहं सुखं प्राप्नोमि किमर्थम् अस्माकं भारतीय अपि अस्माकं मातापितरः अपि एतदेव वदन्ति किल, किमर्थम् इदानीं दुःखम् अनुभवामि, पूर्वकाले कदाचित् किमपि कृतवान् स्यात् इति। तत् प्राप्तं मया एतत् बन्धनं तस्मात् कारणात्, तत् इत्युक्ते तस्मात् कारणात् प्राप्तं मया एतत् बन्धनं। तत् इत्युक्ते अत्र तत् इत्युक्ते किमपि अर्थः भवितुम् अर्हति। इत्युक्ते तस्मात् प्राप्तं, तेन कारणेन प्राप्तं, तदा प्राप्तं, तथा प्राप्तं, तत् प्राप्तं, तावत् प्राप्तम् इति किमपि अत्र अर्थः भवितुम् अर्हति तत् शब्दस्य। प्राप्तं मया एतत् बन्धनं जिह्वालौल्यात्। तत्र बीजानि क्षिपन्ति किल सः,
जिह्वा लौल्यात् इत्युक्ते जिह्वायाः लौल्यं यदा भवति तदनन्तरं जाले पतन्ति इति अर्थः अस्ति। तत्र वेदान्तशास्त्रेषु अपि भवन्ति किल, इन्द्रियार्थेषु यः जनः गच्छति तत्र अग्रे जाले बन्धनं मोक्षणम् आवश्यकं भवति। पुनः मोक्षः कथम् इति आगच्छन्ति, हिरण्यकसमीपे आगच्छन्ति मोक्षणं कुर्वन्ति। एवं अत्र वेदान्तशास्त्रमपि अस्ति। अत्र इत्युक्ते इन्द्रिय लौल्यात् वयं सर्वदा वयं न जानीमः बन्धनं कथं भवति इत्युक्ते। अत्र जालं स्पष्टं दृश्यते, परन्तु अस्माकं जालं तावत् स्पष्टं न दृश्यते। अस्तु, साम्प्रतम् एतत् बहु सम्यक् अस्ति। साम्प्रतं त्वं सत्वरं पाशविमोक्षं कुरु, एतत् स्पष्टमस्ति किल। इदानीं साम्प्रतम् इत्युक्ते इदानीम्, एतदपि मुख्यमस्ति अस्माकं। साम्प्रतम् इदानीं त्वं किं करोतु, इदानीं सत्वरम् इत्युक्ते शीघ्रं पाशविमोक्षं कुरु। तदाकर्ण्य तत् श्रुत्वा हिरण्यकः प्राह, अर्धार्धात् योजनशतात् इत्युक्ते योजनशतात् अर्धार्धात् इत्युक्ते बहु दूरं। योजनशतं अर्धा इस् 50 योजनास्, 25 योजनास् बहु दूरम् अस्ति। 25 योजनास् अर्धार्धात् योजनशतात् आमिषं वीक्षते खगः। सूपर् विजन्, सुप्रीं विजन् खगः इत्युक्ते खगः उपरि भवति किल। आमिषम् इत्युक्ते तत्र भोजनं, मांसभोजनं, जन्तूनां मांसभोजनं भूमौ वीक्षते इत्युक्ते पश्यति, खगः पश्यति, बहु दूरात् पश्यति। अर्धार्धात् योजनशतात् बहु दूरात् पश्यति, परन्तु पार्श्वे बन्धनम् अस्ति इति न पश्यति। बहु दूरम् आहारम् इत्युक्ते किं, जिह्वा लौल्यात् यत् इन्द्रिय लौल्यं भवति, इन्द्रियस्य विषयं भवति, तत् द्रष्टुं शक्नुमः किल, परन्तु बन्धनं द्रष्टुं न शक्नुमः वयं। कथम् अस्माकं बन्धनं भवति इति द्रष्टुं न शक्नुमः इति अर्थः अस्ति। इत्युक्ते बहु दूरात् यत् इच्छा अस्ति, इच्छानुसारेण बहु दूरमपि वयं पश्यामः, परन्तु सोपि पार्श्वस्थितं दैवात् बन्धनं न च पश्यति। अत्र भाष्यमध्ये पश्यामि। सविषादं सदुःखं येन यस्मात् यदा यथा च यत् शुभाशुभम् आत्मनः कर्मफलं यावत् कालपर्यन्तं प्राप्यं भवति तत् कृतान्तवशात् इत्युक्ते भाग्यवशात् कालवशात् तस्मादेव तथा तदा च तावत् कालपर्यन्तं स्वतः उपैति इत्युक्ते प्राप्नोति। जिह्वा लौल्यात् इत्युक्ते रसन चापल्यात्, रसन इत्युक्ते जिह्वा, रसन इन्द्रिया। साम्प्रतम् इत्युक्ते इदानीं, सत्वरं शीघ्रम्। एतत् सर्वं प्रतिपदार्थः भवतां सर्वेषाम् उपयोगः भवति। खगः इत्युक्ते पक्षी, अर्धार्धात् इत्युक्ते पादप्रमाणात्, 1/4 of 100, pada is 1/4. Ardhardat is 1/4 of 100 is 25 yojanas, very far. Yojana shatat, shata yojana durat. Amisham ityukte mamsam bhojanam. Vikshate pashyati. Sopi daivat ityukte durbhagyat, daurbhagyavashat. Parshvasitam bandhanam samipastam bandhanam na pashyati. दैवात् इत्युक्ते दौर्भाग्यात्, दैववशात्। स्पष्टमस्ति किल एतत् श्लोकम्। अर्धार्धयोजनात् योजनशतात् आमिषं वीक्षते खगः, सोऽपि पार्श्वस्थितं दैवात् बन्धनं न च पश्यति इति आश्चर्यम्। पुनः एतत् सुभाषितानि बहूनि सन्ति अत्र।
रविनिशाकरयोर्ग्रहपीडनं गजभुजङ्गविहङ्गविषन् गजभुज गजभुजङ्गविहङ्गमबन्धनं मतिमतां च निरीक्ष्य दरिद्रतां विधिरहो बलवानिति मे मतिः अत्र रविनिशाकरयोः ग्रहपीडनं गजभुजङ्गविहङ्गबन्धनं विहङ्गमबन्धनं मतिमतां च निरीक्ष्य दरिद्रतां विधिरहो बलवानिति मे मतिः अत्र अत्र आश्चर्यमस्ति किम् आश्चर्यं चेत् अहो इत्युक्ते अहो विधिः विधिः इत्युक्ते तत् कालवशं भाग्यवशं सौभाग्यं वा दुर्भाग्यं वा विधि अहो कियत् बलवान् कियान् बलवान् विधिः अस्ति इति आश्चर्यं बलवान् इति मे मतिः किमर्थं चेत् कथं रवि सूर्यस्य वा चन्द्रस्य वा ग्रहणसमये सूर्यग्रहण चन्द्रग्रहणसमये राहु भवति किल ईशः राहु सामान्यः कथं सूर्यस्य ग्रहणं करोति तत् आश्चर्यं किल तत् एकम् आश्चर्यं पुनः गजः इति भवति बहु डेञ्जरस् अस्ति किल यदि गजः धावति चेत् तत्र सैन्यानां नाशः एव भवति तस्यापि बन्धनं भवति लोके तत् आश्चर्यं भुजङ्ग सर्पः अपि बहु डेञ्जरस् तत्रापि बन्धनं भवति सर्पस्यापि बन्धनं भवति लोके इत्युक्ते वाट् आर् वि आफ्टर् आल् इति अर्थः अस्ति एव्रिबडि powerful and powerful people are getting into troubles in this world. What are we after all? That is what the essence of this story is. But this is a wonder. That's what it says. Vidhi means if the times are good, if the times are bad, no one can do anything. Iti sarah asti tatra. Parantu udaharanam vadati. Ravi Suryaha Nishakarayoho Graha Pidanam. तेषामपि पीडनं भवति गज भुजंग विहंग pakshi is such a free bird. It can run away, no one can grab it, but still it can get into panjaram, bandhanam. So that is a wonder is what it says. Matimatam cha nirikshya daridratam. The greatest of the great intelligent people, how is that they become poor? That also is a wonder, he says. Matimatam cha nirikshya daridratam. Vidiraho, aho vidihi. How much this vidhi, kalavasham katam bhavati, kalam kim karoti. So this shloka and then this shloka are very, very popular shlokas like Yavachayena chayada chayatha chayatcha Yavachayatra cha shubha shubham atma karma tasmacha tena cha tada cha tatha cha tatcha Tavacha tatra cha krutanto shati paiti Ravi Nishakarayo Grahana Pidanam Gaja Bhujanga Vihingam Bandanam Matimatam cha Niriksha Daritratam Vidiraho Balavan Timematihi Now, Graha Bhutayorapi Ravi Nishakarayoho Surya Chandrayoho Graha Pidanam Nama Rahujanyam Pidanam Kashtam Bhujangaha Sarpaha Vihangamaha Kagaha Eteshamapi Bandhanam Bhavati Matimatam Ityukte Sudhinam Uttama Dhi Nama intellect Daridratam Vipannavastam Nirikshya Aha Bhagyam Vidhi Nama Bhagyam Bhagyavashati Kalavashati iti Artha Asti Spashtam iti manye etavati Agri gacchami Tatha cha atrapi punah ekam samyak ekam anyat asti अत्र एकैकं पदं भवन्तः पश्यन्तु अत्रापि पूर्वमेव भवताम् एकं एतेषां पदानां परिचयं करोमि अत्र
एवमुक्त्वा चित्रग्रीवस्य पाशं चेत्तुम् उद्यतः स तमाह भद्र इदानीम् अत्र पश्यन्तु व्योम एकान्तविहारिणः इत्युक्ते किं व्योम विहारिणः इत्युक्ते गगने निभृतसञ्चारिणः विहगाः इत्युक्ते पक्षिणः पक्षिणः किं कुर्वन्ति व्योम आकाशे एकान्त इत्युक्ते सुखेन सञ्चारिणः भवन्ति किल सञ्चारिणः भवन्ति गगने विहगाः खगाः पुनः अगाधसलिलम् इत्युक्ते अनवगाह्य तोयात् इदानीं लेक् भवति चेत् स्विम्मिङ्ग् वयम् अवगाह्यते इत्युक्ते taking a dive and swimming in it. Like you dive in it, you know how divers dive in the lake and then swim and enjoy in summer times, right? So that is avagahanam. Avagahanam is swimming and diving into that. But in Samudram, that is not possible. In deep down in Samudram, that is not possible. So that's what it says here. Toyam. Anavagahyam means anavagahyam is not possible to dive that deep. Avagahyam is dive and swim is possible. But even in that place, the creatures there also get in troubles. The sky is so high, nobody can touch there. There also, these khagas will get in trouble. Means there is no place on earth you can be safe if you are thirsty. Go up, there is also trouble. Go down, there is also trouble. Stay in the middle, there is trouble. So troubles are everywhere. It's just amazing how this shloka is. Agada salilat, anavagahya toyat, atyate samudra tapi, nipunaihi, atyate matsya grahana kushalaihi. There are always that hunters who hunt and get it. That Matsya Grahana Kushalaihi. They have means and techniques to get. Meenaha Matsyaha Vadhyante, Vyapadyante. Vadhyante nama kill. They get killed. They get killed wherever they are. Ataha eva iha vishve. Iha ityukte vishve. अस्माकं लोके किं दुर्नीतं नीति विरुद्धं असत्तु वस्तु किं सुकृतम् इत्युक्ते किं सुकृतं किं दुर्नीतम् इत्युक्ते किं पुण्यं किं पापं दुर्नीतम् इत्युक्ते नीति विरुद्धम् असत् वस्तु नीति विरुद्धं पापम् इत्सर्वं किं सुकृतम् इत्युक्ते पुण्यं पुण्यकार्यं वा कश्च स्थान आश्रयने लाभः अस्ति स्थानाश्रयं कुत्र लाभः इति एकः प्रश्नः यतः व्यसनप्रसारितकरः प्रसारित विपत् विपत् रूपं स्वकरं प्रसार्य इत्यर्थः विपत् रूपं. So this troubles, when the troubles have to reach us, they are like they extend hand. The kara is hand. The troubles are always like extending and reaching that wherever that in the sky or in the deep ocean, the hands of the troubles always can reach us. Prasarita karaha. Prasarita means spread, that hand is spread out to reach out to that. It's not that you're far. In Hindi movies also they say, no, like Kanun ka haath lambe hote hai. They say when they catch the villain, you know. So it's the same thing. Like Prasarita karaha is lambe haath. Prasarita karaha.
Vyasana is also that troubles have this long hands, ityarthas. Means we cannot hide anywhere, ityarthas. So very beautiful these words are in entire shloka. That's why I want to first um, get you aware of each of these words. Now it is easy for you to understand the shloka because it is a bit trying to make it easier for you because it is simple, but still get some clear vision on this. Now you can see it. Vyomakanta vicharinopi vihagaha samprapnuvanti apadam iti asti. Vyomakanta vicharinopi vihagaha samprapnuvanti apadam vadhyante nipunaihi agada salinaat मीनाः समुद्रादपि दुर्नीतं किमिहास्ति किं च सुकृतं कः स्थानलाभे गुणः कालः सर्वजनान् प्रसारितकरः गृह्णाति दूरादपि. पुनः वदामः. इदानीं पश्यन्तु, स्पष्टमस्ति इदानीं भवताम् इति मन्ये. व्योमकांत विचारिणः अपि विहगाः संप्राप्नुवन्ति आपदं. तत् स्पष्टमस्ति किल. बध्यन्ते निपुणैः इत्युक्ते दोस् हंटर्स्. निपुणैः अगाध सलिलात् अपि मीनाः समुद्रात् अपि मीनाः बध्यन्ते कैः निपुणैः. तत्रापि सेफ्टी नास्ति. दुर्नीतं किम् अस्ति किञ्च सुकृतं कः स्थानलाभे गुणः. मीन्स् कः गुणः स्थानलाभे इत्यपि. इत्युक्ते पश्यन्तु, दूरतः अपि गृह्णाति इति अस्ति एकं. पुनः स्थानाश्रयेण लाभः अस्ति वा. इदानीं किमपि स्थानं स्वीकरोतु. अहम् आकाशे सुखं भवामि इति तत्र अस्ति वा, अथवा समुद्रे गच्छामि तत्र सुखम् अस्ति अस्ति वा. कुत्र गच्छामि अहं सुखम् इति भवति इति अस्ति वा लाभः. कुत्रापि स्थलम् अस्ति वा इति प्रश्नः. इत्युक्ते कः अपि स्थानलाभः नास्ति इति. कः गुणः स्थानलाभे इति अस्ति. इत्युक्ते दुर्नीतं वा सुकृतं वा करोतु, किमपि करोतु, कुत्रापि स्थानलाभः गुणः इति वक्तुं न शक्नुमः. किमर्थं चेत् कालः सर्वजनान् प्रसारितः गृह्णाति दूरात् अपि. प्रसारितकरः इव कालः किं करोति, सर्वान् अपि गृह्णाति. भारतदेशात् अमेरिका अपि आगच्छतु, अस्मान् सर्वान् कालः गृह्णाति दूरात्. अस्तु, तर्हि एतत् श्लोकं वयम् एकवारं पुनः पठामः. संप्राप्नुवन्त्यापदं बध्यन्ते निपुणैरगाधसलिलात् मीनाः समुद्रादपि दुर्नीतं किमिहास्ति किञ्च सुकृतं कस्तानलाभे गुणः कालः सर्वजनान् प्रसारितकरः गृह्णाति दूरादपि. व्योमकान्त विचारिणोऽपि विहगाः सम्प्राप्नुवन्ति आपदम् बध्यन्ते निपुणैः अगाधसलिलात् मीनाः समुद्रादपि दुर्नीतं किमिहास्ति किञ्च सुकृतं कः स्थानलाभे गुणः कालः सर्वजनान् प्रसारितकरः गृह्णाति दूरादपि. व्योमकान्त विचारिणोऽपि विहगाः सम्प्राप्नुवन्ति आपदम् बध्यन्ते निपुणैः अगाधसलिलात्
मीनाः समुद्रादपि दुर्मीतं किमिहास्ति किञ्च सुकृतं कः स्थानलाभे गुणः कालः सर्वजनान् प्रसारितकरः गृह्णाति दूरादपि स्पष्टमिति मन्ये अग्रे गच्छामः एवमुक्त्वा चित्रग्रीवस्य पाशं चेतुम् उद्यतं सतम् आह इदानीं चित्रग्रीवस्य पाशं चेतुं कः उद्यतः इदानीं पाशं चेतुं कः उद्यतः इदानीं हिरण्यकः हिरण्यकः उद्यतः भवति सिद्धः भवति पाशं चेतुम् इदानीं यदा सः सिद्धः भवति तदा चित्रग्रीवः तं हिरण्यकं वदति आह यदा चित्रग्रीवस्य पाशं छेतुम् उद्यतः भवति हिरण्यकः तम् उद्यतं हिरण्यकं सः चित्रग्रीवः तम् आह तं वदति भद्र भद्र इत्युक्ते हे मङ्गलकारकः मित्र इति अर्थः मित्र सर्वदा मङ्गलमेव चिन्तयति किल अतः भद्रं चिन्तयति इति मङ्गल इति सम्बोधनं भवति मित्रस्य सर्वदा सम्बोधनम् एवं भवितुमर्हति इत्युक्ते हितं चिन्तयति इति अर्थः मङ्गलं हितं चिन्तयति भद्र इति मङ्गलकर पदम् अपि अत एव रामभद्र इत्युक्ते भद्र मा एवं कुरु मामेवं कुरु मास्तु मास्तु एवं मास्तु इति अर्थः अस्ति मामेवं कुरु मा एवं कुरु इति वदति किमर्थं चेत् प्रथमं मम भृत्यानां पाशच्छेदं कुरु तदनन्तरं मम पाशच्छेदं कुरु इति वदति स्पष्टमस्ति हे हिरण्यकः यदा हिरण्यकः चित्रग्रीवस्य समीपं गत्वा पाशच्छेदं करोति तदा चित्रग्रीवः वदति एवं मास्तु एवं मा एवं कुरु एतदपि मुख्यमस्ति अस्माकं वाक्यं मामेवं कुरु don't do that we have to say this so many times in our life we say this so many times मामेवं कुरु this is a good sentence for us to use प्रथमं मम भृत्यानां पाशच्छेदं कुरु तद् अनन्तरं ममापि तदनु ममापि च इति स्पष्टमस्ति एतत् वाक्यं तत् श्रुत्वा कुपितः भवति हिरण्यकः इत्युक्ते भोः न युक्तं that's not appropriate न युक्तं means that's not right so this is also a very good sentence how Hiranyaka reacts uktam bhavata yatah swaminah anantaram vrityaha first the leader he says the leader first then the followers he says and then this is an argument here Kapota says Chitragriva says no all my people first I am last iti savu Hiranyaka vadati no na yuktam that's not right na yuktam uktam bhavata yatah swaminah anantaram vrityaha iti vadati अस्तु प्रायः अत्र मुक्तं भवता अस्तु भृत्याः अनन्तरम् इति वदति सः आह इदानीं चित्रगृहे वदति भद्र मा एवं वद सो दिस् मास्तु मा वदतु एवं मामेवं वद डोंट से लाइक दैट मामेवं कुरु डोंट डू लाइक दैट दिस इज इम्पोर्टेंट फॉर अस सो दिस सेंटेंसेस आर इम्पोर्टेंट फॉर अस so evam means like this don't say like this don't do like this evam means like this right so this sentence is important for us evam kuru evam vada why you should say like this is mad ashrayah
Sarve ete varakaha. They are all dependent on me. Varakaha iti vadati atra. Atra pashyantu, pashyamati ati pashyantu. Yuktam uktam. Nochitam uktam means you didn't say it right. Na yuktam uktam means you didn't say appropriately is what it says. Mad ashrayaha varakaha ityukte kim? These are poor people who are following me. That's why they got in trouble. Because they followed me, they got in trouble like that. Poor guys, you have to help them first like that. So this compassion of Chitragriva is clear in this. Varakaha is Dinaha. Dinaha is poor guys, these are all stuck. First remove them because that shows the leadership and strength. So here in this sentence, it shows how a leader should act, how the leader should take care of his people. It's a very good lesson in the Niti Shastra. Okay. That's what this teaches, no? The manager, how the manager should behave. So when yada Chitragriva ma maivam kuru iti vadati. Prathamam brutyanam pashachedam kuru. Tadanu mama picha iti vadati. Tachutva kupitaha hiranyakaha praha. He gets angry and he says, na yuktam uktam. You didn't say it correctly. You said it opposite, in the reverse order. He says, O hiranyakaha. Na yuktam uktam bhavata. Bhavata uktam. Bhavata yat uktam. Whatever you said is not appropriate. Yataha, because Swaminaha Anantaram, first leader, then the followers, he says. Swaminaha Anantaram Bhrutya. But he doesn't agree with that. Chitragriva. Bhadra, oh my friend, Ma Maivam Vada, don't say like this. Is it like? Mad Ashrayaha Sarve Ete Varakaha. Poor guys, these are all dependent on me. Like Mad Ashrayaha is a Sarve Varakaha. Varakaha itukte Dinaha. Aparam Swakutumbam Parityajya Samagataha. Another thing is, they have left their dearer ones and followed me. That is another reason. So aparam, another reason. Aparam is aparam karma. So that is very, very important lesson for us. Aparam swakutumbam parityajya samagataha. Tat katham etavan matramapi sammanam na karoti. At least this much respect we have to do for these guys who left their dearer ones and followed me. Tat katham etavat matramapi. This much also we cannot do, he says. This is a little, it's the same thing. Whoever gets first, everybody gets, everybody gets free, right? But this little respect also we cannot give them. That's what he says. See the argument here. So, Chitragriva and Hiranyaka, they both argument here. Tat Chitragriva says, Tat katham etavat matramapi. This much also we cannot do. Etavat matram. This is also very important for us. Tat katham etavat matramapi sammanam na kuromi uktam cha na subhashitam. Yah sammanam sada dhatte bhrutyanam kshitipaha adhikam vitta bhavopi tam drishtva te natyajanti karhichit. The leader, when dhatte is when he places, the dhat is placing. Sammanam, when he provides and places that respect to his team members and people. Kshitipaha adhikam. Adhikam means more. He puts them more first than himself. Adhikam is more than himself. Vitta abhave api.
when the leader loses all the money, when he loses everything, then they never leave him. Tam drishtva te na tyajanti karhichit. For whatever the circumstances are, they always support the leader. So this is the greatest lesson for leadership training, like how the followers and team members always are respectful in return. Mangala Shlokena Samapana. Om Sarve Bhavantu Sukhina, Sarve Santu Nidamaya, Sarve Bhadrani Pashyantu, Ma Kaschid Dukkha Bhag Bhavet. Om Shanti Shanti Shanti. Shubhadinam. శుభదినం ధన్యవాదాలు ధన్యవాదములు. ధన్యవాదాలు ధన్యవాదాలు. Namaste. ధన్యవాదాలు. నమస్తే.